बृहस्पतिरुवाच जय देवपरानन्द जय चित्सत्यविग्रह जय संसारलोकज्ञ जय पापहर प्रभो जय पूर्णमहादेव जय देवारिमर्दन जय कल्याणदेवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचामगोचरा जय रागहर श्रेष्ठ जय विद्वेष हराग्रज जय सांब सदाचार जय देव समाहित जय ब्रह्मादि विपूज्य जय विष्णु परामृत जय विद्या महेशान जय विद्या प्रदानिशम जय सर्वांग संपूर्ण नागाभरणभूषण जय ब्रह्मविदां प्राप्य जय भोगापवर्गतः जय कामहर प्राज्ञ जय कारुण्य विग्रह जय भस्म महादेव जय भस्मावगुण्ठितः जय भस्मरतानां तु पाशभङ्गपरायण जय हृत्पङ्कजे नित्यं यतिभिः पूज्य विग्रह श्रीसुत उवाच इति श्रुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थक्लेशनिर्मुक्तो भक्त्या परवशो भवेत् य इदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारङ्गतो भूत्वा परब्रह्माधिगच्छति गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पतिसमुद्बुद्ध्या गुरुभक्त्या मया समः पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदोप्नोति न संशयः तस्मात् भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः इति श्रीमहादेवस्तोत्रं सम्पूर्णम्। ओम अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वास ऋषिः अनुष्टुप् छन्दः त्र्यम्बकरुद्रो देवतार्हां बीजं श्रीं शक्तिं ह्रीं कीलिकं मम मनसोऽभीष्टसिद्ध्यर्थे जपे विनियोगः ह्राम्येत्यादि षड्बीजै षडङ्गिन्यासः ध्यानं शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टा प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वास उवाच प्रणम्य शिरसा देवं स्वयंभूपरमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे जागृतः पातु पातु पार्श्वोहरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयो त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयो पातु मे शम्भो नासिकायां सदाशिवः वागीश पातु मे जिह्वाम् औषो पात्वम्बिकापति श्रीकण्ठः पातु मे ग्रीवां बाहुश्चैव पिनाकधृत् हृदयं मे महादेव ईश्वरो व्याततनन्तरं नाभिं कटिं च वक्षश्च पातु सर्वम् उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूप सदाशिवः स्वरं रक्षतु सर्वेषु गात्राणि च यथाक्रमम् वज्रशक्तिधरं चैव पाशाङ्कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम् शीतोष्णादतकालेषु तुहीनाद्रुमकण्टके निर्मनुष्ये समे मार्गे त्रायिमां वृषभध्वज ते तद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्या
कन्यार्थी लभते कन्यां न भयं विन्दति क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक पाशं खट्वाङ्ग दिव्यस्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा ज्वरभयं छिन्दि सर्वज्वरभयं छिन्दि ग्रहभयं छिन्दि सर्वशत्रुन्निवर्त्यापि सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्योन्नमयति इति स्कन्दपुराणे दुर्वासप्रोक्तं श्रीरुद्रकवचं सम्पूर्णम्। ध्यानं श्वेताम्बरान्विततनुं वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताग्रिं दर्भ्यां धृताभयवरं वरदं शुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि नित्यं वासुदेवस्य नयनं शङ्करस्य विभूषणं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं वन्दे सर्ववर्णभूषितम् आग्नेयभागे सरथो दशाश्व छात्रे यजो यामुनदेश गच्छ प्रत्यङ्मुखस्थश्चतुरश्रपीठे गदाधरो नो वतुरोहिणीशः चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तिरूपं केयूरं मकुटोज्ज्वलं वरदं वन्दे चरणं वासुदेवस्य रोचनं सर्वलोकासेचनकं चन्द्रं तं प्रणतोऽस्म्यहम् सर्वजगजीवयति सुधारसमयैकरे सोमदेहि ममारोग्यं सुधापुरितमण्डल राजा त्वं ब्राह्मणानां च रमाया अपि सोदरः औषधीनां चाधिपति रक्ष मां रजनीपते कल्याणमूर्ते वरद करुणारसवारिधे कलशोदधि सञ्जात कलानाथ कृपां कुरु शिरार्णवसमुद्भूत चिन्तामणि सहोद्भव कामितार्थान् प्रदेहि त्वं कल्पद्रुमसहोदर श्वेताम्बरं श्वेतविभूषणाढ्य गदाधर श्वेतरुचिर्द्विबाहु चन्द्रसुधात्मा वरदः किरीटे श्रेयांसि मह्यं प्रददातु देवः क्षयापस्मारकुष्ठादि तापज्वरनिवारणं सर्वसम्पदमाप्नोति स्तोत्रपाठान्न संशयः इदं निशाकरस्तोत्रं यः पठेत् सततं नरः उपन्द्रवात् समुच्येत नात्र कार्या विचारणा।